42வது தசகம் சகடாசுரவதம் மோட்சாப்திராகம். कदापि जन्मर्षदिने तव प्रभो निमन्त्रितज्ञाति वधूमहीसुरा महानसस्त्वं सविते निधाय सा महानसादौ ववृधे व्रजेश्वरी ततो भवत्राण नियुक्तबालकः प्रभीतिसङ्क्रन्दन सङ्कुलारवैः विमिश्रमस्रावि भवत्समीपतः परिस्फुरत्तारुचटच्छटारव ततस्तथा कर्णन सम्भ्रमश्रम प्रकम्बिवक्षोज पराव्रजाङ्गनाः भवन्तमन्तर्ददृशु समन्ततो विनिष्पतत्तारुणतारुमध्यकम् शिशोरहो किं किमभूतिति धृतं प्रताव्यनन्द पशुपाश्च भूसुराः भवन्तमालोक्य यशोदया धृतं समाश्वसन्नश्रुजलात्तलोकलोचनाः कस्कोऽनु कौस्तुकस्त एष विस्मयो विसङ्कटं यच्च कटं विपाटितं न कारणं किञ्चिदेहीति ते स्थिताः स्वनासिका दत्त करास्त्वतीक्षकाः कुमारकस्यास्य भयोधनार्थिनः प्ररोदने लोलपदाम्बुजाहतम् मया मया दृष्टमनो विपर्यका इति च ते बालक बालका जहुः पिया तथा किञ्चित् जनादनामितं कुमारकाणाम् अतिदुर्कटं वचः भवत्प्रभावाभितुरैरिति मनाकिवाचङ्क्यत दृष्टबूधनैः प्रवालदाम्रं किमितं पतं क्षतं सरोजरम्यो नुकरौ विरोजितौ इति प्रसंसर्पत् करुणातरङ्गिताः त्वदङ्गमापस्पृशरङ्गना जनाः अये सुतं देहि जगत्पते कृपा तरङ्गपादात् परिपादमद्य मे इति स्म सङ्गृह्य पिता त्वदङ्गं मुहुर्मुहुः श्लिष्यति जातकण्टकः अनोनिलीन किलं हन्तुमागतः सुरारिरेवं भवता विहिंसितः सरोजिनो दृष्ट मुमुक्ष्य तत्कथं सशुद्धसत्त्वे त्वयि नीलवान् ध्रुवम् प्रभूजितैस्तत्र ततो द्विजातिभिः विशेषतो लम्बितमङ्गलाशिषः व्रजं निजैर्बाल्यरसैर्विमोहयन् मरुत्पुराधीशरुजां जहीहि मे। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दः गोविन्द।